रूपेक्षुकोदण्डा पञ्चतन्मात्रसायका। निजारुणप्रभापूरमज्जद्ब्रह्माण्डमण्डला। चम्पकाशोकपुन्नागसौगन्धिकलसत्कचा। कुरुविन्दमणिश्रेणी कनत्कोटीरमण्डिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। मुखचन्द्रकलङ्काभमृगनाभिविशेषका। वदनस्मरमाङ्गल्यगृहतोरणचिल्लिका। वक्त्रलक्ष्मीपरीवाह चलन्मीनाभलोचना। नवचम्पकपुष्पाभनासा दण्डविराजिता। ताराकान्तितिरस्कारि नासाभरणभासुरा। कदम्बमञ्जरीक्लृप्तकर्णपूरमनोहरा। ताटङ्कयुगलीभूततपनोडुपमण्डला। पद्मरागशिलादर्शपरिभाविकपोलभूः। नवविद्रुमबिम्बश्रीन्यक्कारिरदनच्छदा। शुद्धविद्याङ्कुराकारद्विजपङ्क्तिद्वयोज्ज्वला। कर्पूरवीटिकामोदसमाकर्षद्दिगन्धरा। निजसल्लापमाधुर्यविनिर्भर्त्सितकच्छपी। मन्दस्मितप्रभापूरमज्जत्कामेशमानसा। अनाकलितसादृश्यचिबुकश्रीविराजिता। कामेशबद्धमाङ्गल्यसूत्रशोभितकन्धरा। कनकाङ्गदकेयूरकमनीयभुजान्विता। रत्नग्रैवेयचिन्ताकलोलमुक्ताफलान्विता। कामेश्वरप्रेमरत्नमणिप्रतिपणस्तनी। नाभ्यालवालरोमालिलताफलकुचद्वयी। लक्ष्यरोमलताधारता समुन्नेयमध्यमा। स्तनभारदलन्मध्यपट्टबन्धवलित्रया। अरुणारुणकौसुम्भवस्त्रभास्वत्कटीतटी। रत्नकिङ्किणिकारम्यरशनादामभूषिता। कामेशज्ञातसौभाग्यमार्दवोरुद्वयान्विता। माणिक्यमकुटाकारजानुद्वयविराजिता। इन्द्रगोपपरिक्षिप्तस्मरतूणाभजङ्गिका। गूढगुल्फा कूर्मपृष्ठा जयिष्णुप्रपदान्विता। नखदीदिति सञ्चन्न नमज्जनतमो गुणा। पदद्वयप्रभाजालपराकृतसरोरुहा। सिञ्जानमणिमञ्जीरमण्डितश्रीपदाम्बुजा। मरालीमन्दगमना महालावण्यशेवधिः। सर्वारुणानवध्याङ्गी सर्वाभरणभूषिता। शिवकामेश्वराङ्कस्था शिवा स्वाधीनवल्लभा। सुमेरुमध्यशृङ्गस्था श्रीमन्नगरनायिका। चिन्तामणिगृहान्तस्था पञ्चब्रह्मासनस्थिता। महापद्माटवी संस्था कदम्बवनवासिनी। सुधासागरमध्यस्था कामाक्षी कामदायिनी। देवर्षिगणसङ्घातस्तूयमानात्मवैभवा। भण्डासुरवधोद्युक्तशक्तिसेना समन्विता।